अथ श्रीकीलकम् ॐ अस्य श्रीकीलकमन्त्रस्य शिवऋषिः अनुष्टुप् छन्दः श्रीमहासरस्वती देवता श्रीजगदम्बापीत्यर्थम् सप्तशती पाठाङ्गत्वेन जपे पाठे विनियोगः। ॐ नमः चण्डिकायै। मार्कण्डेय उवाच ॐ विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्तिनिमित्ताय नमः सोमार्धधारिणे। सर्वमेतद्विजानीय मन्त्राणामभिकीलकम् सोऽपि चेममवाप्नोति सततं जाप्य तत्परः। सिद्ध्यं तुच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्ध्यते। न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जापेन सिद्ध्येत सर्वमुच्चाटनादिकं। समग्राणपि सिद्ध्यन्ति लोकशङ्कामिमां हरः। कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभम्। स्तोत्रं वै चण्डिकायास्तु तच्च गुप्तं चकारसः। समाप्तिर्न च पूर्णस्य तां यथा वनिमन्त्रणाम् सोऽपि चेममवाप्नोति सर्वमेवं न संशयः। कृष्णायां वा चतुर्दष्टामष्टम्यं वा समाहिता ददाति प्रतिगृह्णाति नान्यथैषां प्रसीदति। इत्थमरूपेण कीलेन महादेवेन कीलितं यो निष्कीलां विधानैनां नित्यं जपति संस्फुटं। ससिद्धा सह गणसोऽपि गन्धर्वो जायते नरः न चैवाप्यटतस्तस्य भयं क्वापीह जायते। नापमृत्युवशं याते मृत्यो मोक्षमवाप्नुयात्। ज्ञात्वा प्रारम्भ कुर्वेत न कुर्वाणो विनश्यते। ततो ज्ञात्वैव सम्पन्ना मिदं प्रारभ्यते बुधैः। सौभाग्यादि च यत्किञ्चित् दृश्यते ललना जने तत्सर्वं तत्प्रसादेन तेन जाप्यमुदं शुभम्। शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पतिरुच्यते भवत्येव समग्रापि ततः प्रारभ्यमेव तत्। ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानिः परो मोक्षः स्तूयते सा न किञ्जनैः। इति देव्याः कीलक स्तोत्रं सम्पूर्णम्। ॐ अस्य श्रीनवाणमन्त्रस्य ब्रह्मविष्णुरुद्रारिषयः गायत्र्युष्णिगनुष्टुप् छन्दांसि श्रीमहाकाली महालक्ष्मी महासरस्वतीपीत्यर्थे जपे पाठे न्यासे विनियोगः। ॐ ब्रह्मविष्णुरुद्रऋषिभ्यो नमः शिरसि। ॐ गायत्र्युष्णिगनुष्टुप् छन्दोभ्यो नमः मुखे। ॐ श्रीमहाकाली महालक्ष्मी महासरस्वत्यो नमः हृदे। ऐं बीजाय नमः गुह्ये। ह्रीं शक्त्यै नमः पादयोः। क्लीं कीलकाय नमः नाभौ। ऐं ह्रीं क्लीं चामुण्डायै बिच्चे
करतलगर्विष्टाभ्यां नमः करन्यासः ॐ ऐं अंगुष्ठाभ्यां नमः ॐ ह्रीं तर्जनीभ्यां नमः ॐ क्लीं मध्यमाभ्यां नमः ॐ चामुण्डायै अनामिकाभ्यां नमः ॐ बिज्जे कनिष्ठिकाभ्यां नमः ॐ ऐं ह्रीं क्लीं चामुण्डायै बिज्जे करतलकरपिष्टाभ्यां नमः ॐ हृदयादिन्यासः ॐ ऐं हृदयाय नमः ॐ ह्रीं शीर्षे स्वाहा ॐ क्लीं शिखायै वखट ॐ चामुण्डायै कवचाय हुं ॐ बिच्चे नेत्राय वखट ॐ ऐं ह्रीं क्लीं चामुण्डायै बिच्चे अस्त्राय फट वर्णन्यासः ॐ ऐं नमः शिखायै ॐ ह्रीं नमः दक्षिणनेत्रे ॐ क्लीं नमः वामनेत्रे ॐ चां नमः दक्षिणकर्णे ॐ मुं नमः वामकर्णे ॐ डां नमः दक्षिणनासापुटे ॐ यें नमः वामनासापुटे ॐ वीं नमः मुखे ॐ चें नमः गुह्ये ॐ ऐं प्राच्यै नमः ॐ ऐं आग्नेयै नमः ॐ ह्रीं दक्षिणायै नमः ॐ ह्रीं नैऋत्यै नमः ॐ क्लीं प्रतीच्यै नमः ॐ क्लीं वायव्यै नमः ॐ चामुण्डायै उदिच्यै नमः ॐ चामुण्डायै ऐशान्यै नमः ॐ ऐं ह्रीं क्लीं चामुण्डायै बिच्चे ऊर्ध्वायै नमः ॐ ऐं ह्रीं क्लीं चामुण्डायै